श्रीगोमात्रे नमः। गुरुभक्तिविषये गुरुशिष्यसम्भाषणम्। स्वामिन् लोके कलत्रयं धनं पुत्रपौत्रादयः गृहं बान्धवास्य एतत्सर्वं लभ्यते। किदं जीवनस्य परमार्थं? गुरुः वत्सः शृणुः। कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवः सर्वमेतद्विजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं शिष्याः स्वामिन् अस्य श्लोकस्य का भावः? गुरुः वत्सः यदि मनः गुरोः रङ्गिपद्मे न लग्नं तर्हि कलत्रधनाधिकं सर्वं व्यर्थमेव। गुरुभक्तिः विनः जीवनं निष्फलं भवति। शिष्याः ओहो अवगतं स्वामी, गुरुभक्तिः एव प्रधानमिति। गुरुः साधु वत्सः, एवमेव गुरुचरणसेवया जीवनं पावनं भवति। गुरुकृपा हि केवलं ज्ञानं